नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इको एणचि एचो यवायावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्युट्सु आटश्च उपसर्गादृतिधातौ वासुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च ऋत उत् ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हषि च। लघुसिद्धान्तकौमुद्याः अच्सन्धिप्रकरणे प्रथमः यण्सन्धिः अस्माभिः अधीतः। यण्सन्धेरनन्तरम् अनचि च इत्यनेन द्वित्वस्य प्राप्तिः कथं भवति। अनचि च इत्यनेन द्वित्वे कृते यदि झष् वर्णः तत्र अस्ति झष् वर्णस्य द्वित्वं क्रियते तदा झलां झष् झषि इत्यनेन प्रथमस्य झष्ट्वं भवति इत्यपि ज्ञातवन्तः। तृतीये खण्डे यण्सन्धौ कृते तत्र लोपः भवति वा इति प्रश्नम् उत्थाप्य न भवति लोपः इति समाधानं ददाति ग्रन्थकर्ता। तत्र लोपस्य प्राप्तिः कथं तस्य निषेधश्च कथम् इति अस्माभिः ज्ञातव्यमस्ति। एतानि पदानि सर्वत्र शास्त्रे स्मर्तव्यानि। प्रवृत्तिः अथवा प्रवर्तते इति चेत् सूत्रेण उक्तं कार्यं भवति। यथा यण् प्रवर्तते इको एणचि इति सूत्रं प्रवर्तते इत्युक्ते तत्र यणादेशः भवति इत्यर्थः। विकल्प्यते द्वित्वं विकल्प्यते लोपः विकल्प्यते इत्युक्ते एकस्मिन् पक्षे भवति अपरस्मिन् पक्षे न भवति इत्यर्थः। प्राप्नोति अथवा प्राप्तिः इत्युक्ते कस्यचित् सूत्रस्य प्रवृत्तिसम्भवः विद्यते। सूत्रः प्रवर्तितुं शक्नोति किन्तु केनचित् कारणेन सूत्रस्य प्रवृत्तिः न भवति इति अर्थः प्राप्ति शब्दस्य। किमर्थं न भवति केन कारणेन इति निषेधः अथवा बाधः इत्युच्यते। केन कारणेन तस्य सूत्रस्य प्रवृत्तिः न भवति इति। इदानीम् अत्र प्राप्तिः निषेधः कस्य प्राप्तिः लोपस्य प्राप्तिः तस्य निषेधः कथम् इति बोधयितुम् अत्र सूत्रद्वयम् एकं वार्तिकं च विद्यते। कृपया पूर्णं श्रुत्वा एव प्रश्नाः प्रष्टव्याः। आदौ प्रश्नान् न पृच्छन्तु। अहं खण्डं समापयामि अन्ते एव प्रश्नाः प्रष्टव्याः। तत्र प्रथमं सूत्रमस्ति संयोगान्तस्य लोपः इति। संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इति सूत्रार्थः दीयते लघुकौमुद्याम्। इदं सूत्रम् अष्टमाध्याये द्वितीयपादे 23 सूत्रं भवति। संयोगान्तस्य लोपः इति पदस्य इति अधिकारः अत्र अस्ति। पूर्वत्रासिद्धम् इत्यपि अधिकारः अस्ति। ततः पूर्वं पदस्य इति अधिकारः। संयोगान्तस्य पदस्य लोपः इति अन्वयः। पूर्वत्रासिद्धम् इत्यस्य विषये अग्रे पश्यामः। विधिसूत्रं भवति येन लोपः विधीयते। कस्य लोपः भवति संयोगान्तस्य पदस्य इति अन्वयः। तर्हि संयोगान्तस्य लोपः पदस्य इत्यधिकारः एवं पूर्वत्रासिद्धं। सम्पूर्णसूत्रमस्ति संयोगान्तस्य पदस्य लोपः। संयोगान्तस्य इति षष्ठी विभक्तौ एकवचनान्तं पदस्य इत्यपि षष्ठी विभक्तौ एकवचनान्तं।
लोपः इति प्रथमा। तर्हि किं भवति अनेन सूत्रेण कार्यं किं विधीयते? लोपः विधीयते। कस्य स्थाने लोपः भवति? संयोगान्तस्य पदस्य। पदस्य इति विशेष्यं, तस्य विशेषणमस्ति संयोगान्तस्य। एवञ्च संयोगान्तस्य इत्यत्र समासः विद्यते। संयोगः अन्तः यस्य सः संयोगान्तः। यस्य पदस्य अन्ते संयोगः विद्यते। संयोगः नाम कः? अस्माभिः संज्ञाप्रकरणे अधीतं हलोनन्तरा संयोगः। तर्हि कस्यचित् पदस्य अन्ते, पदं नाम किं? तदपि अस्माभिः संज्ञाप्रकरणे दृष्टं सुप्तिङन्तं पदम्। तर्हि किमपि सुबन्तम् अस्ति अथवा किमपि तिङन्तम् अस्ति, तस्य अन्ते संयोगः अस्ति चेत् तदा किं भवति? लोपः भवति। क्षम्यताम्, अत्र जश् इत्यस्य लोपः इत्युक्ते अदर्शनं लोपः इत्यनेन लोपसंज्ञा विधीयते। तस्य अदर्शनं भवति इत्यर्थः। पदस्य अन्ते संयोगः अस्ति चेत् तत्र लोपः भवति। कस्य लोपः इति पुनः उच्यते। तत्र संयोगान्तं यत् पदं तस्य अन्तिमवर्णस्य लोपः भवति इति सूत्रार्थः दीयते। संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इत्यत्र अन्त इति द्विवारं श्रूयते। एकेन किमुच्यते? एकं पदम् अस्ति, तस्य अन्ते संयोगः भवेत्, तस्मिन् संयोगे यः अन्तिमवर्णः तस्यैव लोपः भवति, न तु सम्पूर्णस्य संयोगस्य। यथा अग्रे उदाहरणं प्रदर्श्यते। अभवन्त् इत्यस्ति इति चिन्तयामः। इदं तिङन्तं पदं भवति। भूधातोः लङ् लकारे प्रथमपुरुषे बहुवचने अभवन्त् इति भवति। कुत्रचित् तत्र प्रक्रिया इति भवति। प्रत्ययस्य योजनं कृत्वा अस्माभिः कार्याणि क्रियन्ते। मध्ये कदाचित् अभवन्त् इत्यस्ति। अभवन्त् इति पदं कथं पदं? तिङन्तत्वात् पदं भवति। पदस्य अन्ते किमस्ति? न त् इत्येतयोः संयोगः अस्ति। तर्हि अभवन्त् इति संयोगान्तं पदम्। अनेन सूत्रेण किमुच्यते? संयोगान्तस्य पदस्य लोपः भवति इत्युच्यते। तर्हि कस्य लोपः? पूर्णस्य पदस्य लोपः भवति वा अथवा संयोगे वर्णद्वयमस्ति उभयोः लोपः भवति वा इति चेत् तथा न। तत्र संयोगे यः अन्तिमः वर्णः, तस्मिन् पदे यः अन्तिमः वर्णः अस्ति तकारः, तस्यैव लोपः भवति इति सूत्रार्थः। संयोगान्तं यत् पदं तदन्तस्य अन्तिमवर्णस्य लोपः भवति। किमर्थं? कथं ज्ञायते अन्तिमवर्णस्यैव लोपः भवति इति चेत् तत्र काचित् परिभाषा विद्यते। परिभाषा नाम का? अनियमे नियमकारिणी परिभाषा। यत्र सूत्रस्य अर्थज्ञाने अथवा सूत्रेण विहितं कार्यं कथं करणीयम् इति विषये सन्देहः भवति, तत्र वयं परिभाषासूत्रं पश्यामः। अत्र अलोन्त्यस्य इत्यनेन इति परिभाषासूत्रं विद्यते। प्रथमाध्याये प्रथमपादे एव इदं सूत्रम् अस्ति। अष्टाध्यायीं पश्यामः चेत् प्रथमाध्यायस्य प्रथमपादः यः अस्ति तत्र बहुमुख्याः संज्ञाः परिभाषाश्च विद्यन्ते। तत्रैव इयम् अपि परिभाषा अस्ति। षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। यत्र कुत्रापि वयम् आदेशं वदामः, आदेशे बहवः वर्णाः सन्ति चेत् तदा अन्तिमवर्णस्य आदेशः भवति।
आदेशे एकः एव वर्णः अस्ति चेत् क्लेशः नास्ति। यथा इकः यण् इत्युक्ते आदौ इकारः अस्ति, इकारस्य स्थाने यण् भवति, तत्र क्लेशः नास्ति, यतोहि स्थानी एकः एव वर्णः, तस्य स्थाने आदेशः इत्युक्ते सः अस्य स्थाने एव भवति। यत्र तु स्थानिनि बहवः वर्णाः सन्ति, यथा अत्र किमुक्तं, पदमस्ति, एकं पदं, पदे बहवः वर्णाः सन्ति, तत्र आदेशः विधीयते चेत् कस्य भवति सः आदेशः इति चेत् अन्त्यस्य अलः इत्यर्थः। सामान्यतः दिस् इस् अ डिफॉल्ट रूल, यत्र कुत्रापि स्थानिनि बहवः वर्णाः सन्ति चेत् अन्तिमवर्णस्य स्थाने आदेशः भवति इति सामान्यं सूत्रम्। अस्य अपवादाः सन्ति, अग्रे जानीमः। इदानीं तु सामान्यसूत्रस्य एव प्रयोगः। षष्ठी स्थाने योगा इति सूत्रात् अनुवर्तते अलोन्त्यस्य इति द्विपञ्चाशं सूत्रमस्ति। स्थाने षष्ठी अन्त्यस्य अलः इति पदत्रयमस्ति। स्थाने नाम कस्यचित् स्थानी अस्ति, तस्य प्रसंगे विधीयमानः आदेशः इति अध्याहारः क्रियते। अध्याहारः वाक्यस्य पूर्णता सम्पादनार्थम् अस्माभिः अर्थानुगुणं तत्र किञ्चित् पदम् अध्याह्रियते। पूर्वमपि दृष्टं। So अध्याहार is where we supply a particular word to complete the meaning. अत्र कः अर्थः? स्थाने विधीयमानः आदेशः। So यः कोऽपि आदेशः कस्यचित् स्थाने भवति चेत् षष्ठ्या निर्दिष्टस्य अन्त्यस्य अलः भवति। कस्य भवति सः आदेशः? अन्त्यस्य अलः। अल् इत्युक्ते अ इ उण् इत्यत्र अकारादारभ्य हल् इत्यत्र लकारपर्यन्तं यः कोऽपि वर्णः। सो अल् इति सर्वेषां वर्णानां ग्रहणं करोति। So al is a pratyahara which indicates any letter. So antyasya alaha, the last letter of the sthani is replaced by the adesha by default. Iti asyaha paribhashayaha arthaha. परिभाषा सूत्रम् अल् इत्यनेन सर्वे वर्णाः गृह्यन्ते, षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। इदानीं संयोगान्तस्य पदस्य लोपः भवति। कस्य भवति सः लोपः? अन्त्यस्य अलः भवति। अत्र एतत् स्मर्तव्यं, लोपः अपि आदेशः इत्येव परिगण्यते। यद्यपि अस्माभिः लोपः अदर्शनं पृथक्तया तत्र गृहीतं, कुत्र आदेशः आगमः लोपः इति, किन्तु लोपः अपि आदेशः, it is like a null substitution, right? So you are replacing something with zero. So deletion is as good as, replacing it with a null or a void. अतः लोपः अपि आदेशः। संयोगान्तस्य पदस्य लोपः इत्युक्ते पदस्य अन्तिमवर्णस्य लोपः भवति इत्यर्थः। नो चेत् किं करणीयं? पूर्णं पदमेव गच्छति चेत् तत्र किमपि न शिष्यते, तत्तु न इष्यते। अतः संयोगान्तं यत् पदं तस्य अन्तिमवर्णस्य लोपः भवति इत्यर्थः स्वीक्रियते। इदानीम् अत्र भूधातोः लङ् लकारे प्रथमपुरुषे बहुवचनं, तत्र भू इति धातुः, झि इति प्रत्ययः। अस्य विषये अधुना एव ज्ञातव्यं नास्ति। अत्र बहुविधं परिवर्तनं भवति। तत्र भू इत्यस्ति, तत्र अभू इति भवति, झि इत्यस्य स्थाने अन्ति इति भवति, मध्ये अकारः भवति, बहूनि सोपानानि सन्ति। अन्ते किं भवति? अभवन्त् इत्यत्र अस्ति।
अभवन्त् इति तिङन्तं तत्र झि इति तिङ् प्रत्ययः तिङन्तत्वात् इदं पदं पदस्य अन्ते नकार तकारयोः संयोगः अस्ति संयोगान्तं पदं तस्य अन्तिमवर्णस्य तकारस्य लोपः भवति संयोगान्तस्य लोपः इति सूत्रेण रूपं किमस्ति अभवन् इति रूपं भवति. Okay, so this is the actual process of deriving abhavan. Abhavat, abhavatam, abhavan, apathat, apathatam, apathan इत्यादि सर्वत्र संयोगान्तस्य लोपः इत्यनेन लोपः क्रियते. लोपः भवति चेत् तत्र अभवन् अपठन् इत्यादि रूपं सिद्ध्यति. स्पष्टम्. इदं संयोगान्तस्य लोपः इति सूत्रस्य अर्थः उदाहरणं च. This sutra by itself does not have anything to do with yand sandhi. It applies everywhere. यत्र कुत्रापि पदस्य अन्ते संयोगः अस्ति चेत् तत्र अनेन सूत्रेण लोपः भवति. इदानीम् अस्माकम् उदाहरणे संयोगान्तलोपस्य प्राप्तिः अस्ति. प्राप्तिः नाम संयोगान्तलोपः संयोगान्तस्य लोपः इति सूत्रेण लोपः भवितुम् अर्हति इति काचित् आशंका. कथं भवति इति चेत् सुधीभिः उपास्यः इत्यत्र समासः इति मया बहुधा उक्तं. समासः केषां भवति? सुबन्तानामेव समासः. क्वचित् अपवादाः सन्ति किन्तु प्रायेण सुबन्तानामेव समासः. समासे किं भवति? सामान्यतः समासं कुर्मः तत्र सुप्रत्ययानां लोपः भवति प्रातिपदिकम् एव शिष्यते इति सामान्य प्रक्रिया. यथा सीतायाः पतिः इति वयं समासं कुर्मः. षष्ठी तत्पुरुष समासः. सीतायाः इति एकं सुबन्तं, पतिः इति अपरं सुबन्तं. तत्र किमस्ति इति चेत् सीता इति प्रातिपदिकम् अस्ति. अनन्तरं तत्र षष्ठी विभक्तेः प्रत्ययः अस्ति. सः ङस् इति प्रत्ययः षष्ठी विभक्ति एकवचनस्य प्रत्ययः अस्ति. एवमेव पति इत्यत्र प्रातिपदिकं भवति. प्रथमा विभक्तौ एकवचनान्तः प्रत्ययः अस्ति. समासं यदा कुर्मः तदा किं भवति? प्रत्ययस्य लोपः भवति. उभयोः पूर्वपदम् उत्तरपदम् उभयोः प्रत्ययस्य लोपः भवति. प्रातिपदिकं सीतापति इति योजयामः चेत् सीतापति इति प्रातिपदिकम् अस्ति. ततः पुनः सीतापति इति इकारान्तं प्रातिपदिकं स्वीकृत्य सुप्रत्ययः पुनः योज्यते. सीतापतिः, सीतापति, सीतापतयः इति रूपं भवति. इति समासस्य सामान्य प्रक्रिया ज्ञाता स्यात्. यतोहि कोविदस्तरे एव समासानां विषये पाठितमस्ति. एवं यदा सुबन्तयोः समासः भवति तत्र सुप् प्रत्ययः अस्ति. सः लुप्तः. किन्तु प्रत्ययलोपे प्रत्ययलक्षणम् इति काचित् परिभाषा अस्ति. प्रत्ययस्य लोपः भवति चेदपि इदं सुबन्तम् इत्येव अस्माभिः परिगण्यते. यत्र कुत्रापि प्रत्ययः आगच्छति गच्छति. अव्ययानां विषये मया उक्तं किल. अव्ययं चेदपि तत्र च इति अव्ययं. तत्र सुप्रत्ययं योजयित्वा सुप्रत्ययस्य लोपं कुर्मः. किमर्थं? लोपं कुर्मः चेत् इदं सुबन्तं भवति. यद्यपि प्रत्ययः न श्रूयते तथापि इदं सुबन्तमेव. सर्वत्र यथा दधि इति प्रातिपदिकम् अस्ति. प्रथमा विभक्तौ एकवचने किं भवति? प्रत्ययस्य लोपः भवति. पुल्लिङ्गे हरिः इत्यत्र प्रत्ययस्य विसर्गभागः श्रूयते. नपुंसकलिङ्गे प्रत्ययस्य लोपः भवति. प्रत्ययः लुप्यते चेदपि इदं सुबन्तमेव. सर्वत्र अयमेव नियमः व्याकरणे. The moment you do a pratyaya, that pratyaya will always
protect its existence. That is, you always identify it as the pratyayanta, whether the pratyaya is heard or deleted. एवञ्च सुबन्तानां समासः क्रियते चेत् अत्र सुधी इति सुबन्तं, सुबन्तत्वात् सुधी इति पदम्. इदानीं किं कृतम्? ईकारस्य यकारः कृतः, सुध्य इति यदस्ति तत् पदं भवति. So the same thing, you are just modifying it slightly, but it is still a pada. सुधीभिः इत्यत्र यत् पदमासीत् तत्र प्रत्ययस्य लोपं कृत्वा सुधी इति प्राप्तवन्तः, इदमपि पदम्. इदानीम् अत्र ईकारस्य यणादेशं कृत्वा सुध्य इति प्राप्तवन्तः, इदमपि पदम्. पदमस्ति, पदस्य अन्ते किमस्ति? संयोगः अस्ति, धकारः यकारः. संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इत्यनेन यकारस्य लोपः प्राप्नोति. So there is the possibility of applying sanyogantasya lopaha here to say that I can delete this yakara. The sutra is sanyogantasya lopaha. Spashtam. Sarvatra yatra yatra vayam padadvayasya madhye समस्तपदं वा व्यस्तपदं वा यत्र यत्र पदद्वयस्य मध्ये वयं यण् सन्धिं कुर्मः तत्र सर्वत्रापि लोपः, संयोगान्तस्य लोपः इत्यनेन लोपः प्राप्नोति. यथा इति अपि इति इति पदं, तत्र यणादेशः क्रियते चेत् इत्य इत्यपि पदम्. पूर्वं यत्र अच् आसीत् तस्य स्थाने हल् भवति, अतः हल् द्वयं संयोगः भवत्येव. You will always have a sanyoga when you do yan sandhi, right? So everywhere you will end up with a sanyoga. Sanyogantam padam तदन्तस्य लोपः स्यात् इत्यनेन यत्र यत्र वयं पदद्वयस्य मध्ये यण् सन्धिं कुर्मः तत्र सर्वत्रापि संयोगान्तस्य लोपः इत्यनेन लोपस्य प्राप्तिः अस्ति. प्राप्तिः अस्ति, लोपः न भवति. यदा मया प्राप्तिः इति उक्तं न भवति इत्येव. किमर्थं न भवति इति प्रश्नः. तत्र एकं वार्तिकं बोधयति. तस्य वार्तिकस्य बोधनार्थमेव संयोगान्तस्य लोपः इति सूत्रस्य विवरणं कृतं. तत्र लोपस्य निषेधं कर्तुं वार्तिकमस्ति. इति यलोपे प्राप्ते इति लघुकौमुद्याः वचनं. कः अर्थः? संयोगान्तस्य लोपः इति सूत्रेण सुध्युपास्यः इत्यत्र संयोगान्तं यत् पदं सुध्य इति तत्र यकारस्य लोपे प्राप्ते यणः प्रतिषेधो वाच्यः इति साक्षात् वार्तिकमस्ति. संयोगान्तस्य लोपः इति सूत्रे इदं वार्तिकं पठ्यते. संयोगान्तलोपः यण् वर्णानां न भवति इति साक्षात् प्रतिषेधः. It is a direct negation saying संयोगान्तस्य लोपः will not apply for the यण् letters. य व र ल एतेषां संयोगान्तलोपः न भवति इति अनेन वार्तिकेन उच्यते. यण् वर्णानां संयोगान्तलोपः न भवति इत्यर्थः. अद्यतन गृहकार्यम् इदमेव. अत्र विशिष्य इत्युक्ते अभ्यासं कर्तुं किमपि नास्ति. We are not doing any work. संयोगान्तलोपस्य प्राप्तिं निषेधं च स्ववाक्यैः वर्णयत. Explain how we have the possibility of sanyogantalopa and how is it prevented in your own words, preferably in Samskrita. संस्कृतेन शक्यते चेत् वदन्तु, तदा एव शास्त्रे उत्तरं कथं ज्ञातव्यं, कथं लेखनीयम् इति ज्ञायते. विषयः लघुः एव. वस्तुतः अत्र किमपि न क्रियते. सुध्युपास्यः इत्यत्र रूपद्वयं यदधीतम्, एकधकारः ध इति तदेव उत्तरम्. अत्र संयोगान्तलोपस्य प्राप्तिः कथं, तस्य निषेधः कथं क्रियते इति शास्त्रविचारः. यथा मया उक्तं, शास्त्रे केवलं किं भवति इति नोच्यते,
किं न भवति किमर्थं न भवति इत्यपि उच्यते तदर्थम् इदम् उच्यते इदानीं प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति अत्र उत्तराणि ईमेल द्वारा प्रेषणीयानि वा प्रेषणीयानि न सन्ति उत्तरं वयम् अपलोड कुर्मः भवन्तः लिखन्तु लिखित्वा तत्र तुलनां कुर्वन्तु so I will have an exercise sometime yatra bhavatam uttaram parishilayitum prayatnam karomi kintu idanim tu preshaniyam nasti lekhitum prayatnam kuruvantu tadanantaram तत्र आरोपितम् उत्तरं दृष्ट्वा परिष्कारं कर्तुम् अर्हन्ति विषये प्रश्नः अस्ति चेत् पृच्छन्तु ओके प्रश्नाः सन्ति अतः उत्तरम् उक्त्वा ददामि You have given example for a hal varna ending word. Are there any ach varna ending also? Ach varnah ante asti chet sah sanyogah na bhavati kila. Sanyogah ityukte halonantara sanyogah. Hal varnah eva bhaveyuh tatra. Ach varnah asti chet tatra sanyogah na bhavatyeva. Ante. Atah hal varnah eva bhavet tatra. संयोगान्तस्य लोपः इति तु यण् सन्धौ एव भवेदिति नास्ति यत्र कुत्रापि भवितुम् अर्हति पदान्ते वर्णत्रयस्य संयोगः अस्ति चेत् एकस्य एव वर्णस्य लोपः वा इति आम् तत्र संयोगः अस्ति चेत् तस्य अन्त्यस्य वर्णस्य एव लोपः इति भवति उदाहरणानुगुणं कदाचित् तत्र वर्णद्वयम् अस्ति चेत् द्विवारं संयोगान्तस्य लोपः इत्यनेन लोपः कर्तुं शक्येत so it depends on a specific one but you have to delete only one at a time अलोन्त्यस्य इति सूत्रस्य का प्रसक्तिः अलोन्त्यस्य इति परिभाषा सूत्रं संयोगान्तस्य पदस्य लोपः भवति इत्युक्ते पदस्य पूर्णस्य लोपः भवति वा इति प्रश्ने पूर्णस्य पदस्य न भवति अन्तिमवर्णस्यैव लोपः भवति इति तेन सूत्रेण उच्यते अत्र मया किमुक्तं संयोगान्तस्य लोपः इति सूत्रे अन्तिमवर्णः हल् वर्णः एव भवेत् इति नास्ति अलोन्त्यस्य इति सूत्रं तु सर्वत्र प्रवर्तते तत्र अन्तिमः अच्वा हल्वा so please remember अलोन्त्यस्य इति भिन्नं संयोगान्तस्य लोपः इति भिन्नं अलोन्त्यस्य इति परिभाषा सूत्रं सर्वत्र प्रवर्तते आदेशः अन्तिमस्य वर्णस्य सः अज्वर्णः वा हल्वर्णः वा तस्य भवति इत्येव अलोन्त्यस्य इत्यस्य अर्थः तत्र अच् अपि भवति हल् अपि भवति संयोगान्तस्य लोपः इत्यत्र तु संयोगः भवेत् इत्यस्ति इत्यतः तत्र हल् वर्णः एव भवति अज्वर्णः न भवति